ओम श्रीराम जय राम जय जय राम। संस्कृत वाङ्मयलोके रामायणं च महाभारतम् इति द्वौ महाकाव्यौ प्रसिद्धौ। रामायणस्य कालः त्रेतायुगः, पश्चात् आगतस्य महाभारतस्य कालः द्वापरयुगः। तदेव कारणात् रामायणम् आदिकाव्यम् इति वदितुं शक्नुवन्ति। अपि च अस्य महाकाव्यस्य रचयिता श्री वाल्मीकि महामुनिम् आदिकविः इति वदन्ति। संस्कृतभाषायां रामायणं तु प्रायः प्रथमं कवितासङ्कलनम् इति अपि भवति। अस्तु, रामायणम् इति अस्य शब्दस्य अर्थं किम्? रामायणम् इत्युक्ते रामस्य आयनम् अथवा श्रीरामचन्द्रस्य जीवनस्य प्रयाणम् इति भवति। सम्पूर्णरामायणे सामान्यतः 24,000 श्लोकानि सन्ति। सम्पूर्णरामायणं 15 निमिषे वदितुं शक्नुवन्ति वा इति पृष्ट्वा 15 निमिषम् अहं तु 15 क्षणानि एव वदितुम् इच्छामि। एकश्लोकी रामायणम् अस्ति खलु। पूर्वं रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम् इति। एतत् श्लोके रामायणस्य प्रमुखानि घटनानि निरूपितानि। यथा श्रीरामचन्द्रस्य अरण्यगमनं, तत्र हिरण्मयमृगस्य हननं, पश्चात् सीतायाः अपहरणं, तत्पश्चात् रामसुग्रीवयोः सम्भाषणं, वालिनः हननं, पश्चात् लङ्कापुरीदाहनं, सेतुनिर्माणं, तत्पश्चात् अन्ते रावणं च कुम्भकर्णस्य हननं। रामायणे, सम्पूर्णरामायणे 7 काण्डानि भवन्ति। बालकाण्डम्, अयोध्याकाण्डम्, अरण्यकाण्डं, किष्किन्धाकाण्डं, सुन्दरकाण्डं, युद्धकाण्डम्, अपि च उत्तरकाण्डम् इति भवति। इदानीं वयं किञ्चित् विवरे गच्छामः। परन्तु विषयमेकम्, एतत् महाकाव्ये अनेकाः कथाः च उपकथाः सन्ति। समयाभावकारणात् इदानीम् अहं केवलं प्रमुखान् विषयान् कथयामि। रघुवंशीयः श्रीरामचन्द्रस्य पिता अयोध्याधिपतिः दशरथमहाराजः। महाराजस्य 3 पत्न्यः आसन्, कौसल्या, कैकेयी, सुमित्रा इति। दशरथ कौसल्यायोः पुत्रः श्रीरामः, दशरथ कैकेय्योः पुत्रः भरतः, दशरथ सुमित्रायोः पुत्रौ लक्ष्मणशत्रुघ्नौ। आं खलु। राजगुरोः वसिष्ठमुनेः अनुमतिं प्राप्य विश्वामित्रमुनिनः मार्गदर्शने राजकुमाराणां विद्याभ्यासः अभवत्। तत्समये मुनिनः आश्रमम् आक्रमणं कृतानां सर्वाणां राक्षसानां हननं रामलक्ष्मणाभ्यां द्वारा अभवताम्। विशेषतः ताटकायाः हननम् इति अहं मन्ये। तत्पश्चात् अहल्यायाः शापविमोचनमपि श्रीरामं कृतवान्। तत्पश्चात् महामुनि विश्वामित्रस्य अनुज्ञेन राजकुमारौ रामलक्ष्मणौ मिथिलानगरीं प्राप्तवन्तौ। तत्र महाराजजनकेन आयोजितस्वयंवरे श्रीरामः शिवधनुसं भेद्य विजयं प्राप्य सीतादेवीं विवाहितवान्। तत्पश्चात्
अयोध्यां गमनसमये परशुरामगर्वभङ्गप्रसङ्गः सञ्जातः। कालक्रमेण दशरथमहाराजः राज्यस्य भारम्, अयोध्याराज्यस्य भारं ज्येष्ठाय पुत्राय दातुम् इच्छितवान्, श्रीरामं दातुम् इच्छितवान्। पूर्वे एकदा यदा दशरथमहाराजः युद्धे अर्दितः अभवत् तदा तस्य भार्या कैकेयी तं रक्षितवती आसीत्। सन्तुष्टः महाराजः तदा द्वौ वरौ दत्तवान् आसीत्। सूक्तसमये एतौ वरौ उपयोज्यामि इति सा उक्तवती आसीत्। इदानीं यदा महाराज दशरथः श्रीरामचन्द्रस्य पट्टाभिषेकस्य घोषणां कृतवान् तदा कैकेयी आगत्य तयोः वरयोः स्मारयित्वा पृष्टवती, आर्य प्रथमः वररूपेण श्रीरामचन्द्रस्य वनवासं, द्वितीयः वररूपेण भरतस्य पट्टाभिषेकं भवतु इति। एतत् श्रुत्वा महाराज दशरथः खिन्नः दुःखितः अभवत् चेदपि अस्तु इति उक्तवान्। पितृवाक्यपरिपालनार्थं श्रीरामचन्द्रः सीतालक्ष्मणसमेतं काननं प्रति गतवान्। कालक्रमेण पुत्रवियोगेन महाराज दशरथः स्वर्गस्थः अभवत्। सर्वं वृत्तान्तं श्रुत्वा आगतः भरतः ज्येष्ठजः श्रीरामः एव अस्माकं महाराजः इति उक्त्वा श्रीरामम् अन्वेष्टयितुं काननं प्रति गतवान्। तत्र कानने चित्रकूटे श्रीरामं मिलितवान्। पितृवाक्यपरिपालनम् एव अहम् अनुवर्ते इति श्रीरामः स्वस्य निर्धारं दत्तवान्। दुःखितः भरतः श्रीरामचन्द्रस्य पादुके न्यासरूपेण नीत्वा अयोध्यां प्रति गतवान्। तत्र दण्डकारण्ये विराटस्य हननं, शरभङ्गमुनेः मिलनं, सुतीक्ष्णमुनेः मिलनं, अगस्त्यमुनेः अनुग्रहम्, अपि च जटायुमहाराजस्य सेवनम् इत्यादि घटनानि घटितानि। किञ्चित् कालानन्तरम् एकदा परिस्थित्यानुसारं लक्ष्मणः शूर्पणख्याः नासिकां छेदितवान्। कुपितः रावणः कुटिलत्वेन मारीचस्य साहाय्यं नीत्वा सीतापहरणं कृतवान्। दुःखितः श्रीरामः सर्वत्र सीतान्वेषणं कृतवान्। अग्रिमप्रसङ्गः रामायणे महत्तरं घट्टमेकम् इति मम विचारः। यतः किष्किन्धानगर्यां श्रीरामचन्द्रस्य सुग्रीवेन सह अपि च हनुमन्तेन सह मिलनम् अभवत्। पश्चात् विविधकारणात् सुग्रीवस्य भ्रातारं गर्वितं वालिनं श्रीरामः मारितवान्। पश्चात् सुग्रीवस्य सैन्यस्य सहायेन सीतान्वेषणं पुनरात्तवान्। सीताम् अन्वेष्टुं गतवान् हनुमन्तः दक्षिणदिशे समुद्रोल्लङ्घनं कृत्वा लङ्कानगरीं प्राप्तवान्। तत्र सीतादेवीं प्राप्य श्रीरामचन्द्रस्य चूडामणिं दत्तवान्। अपि च श्रीरामः शीघ्रमेव आगत्य भवती विमोचयन्ति इति आश्वासयित्वा प्रत्यागतवान्। आगमनात् पूर्वं रावणस्य प्रासादं गत्वा श्रीरामचन्द्रस्य शान्तिप्रस्थानम् अपि दत्तवान्। परन्तु यदा सः अहङ्कारी राक्षसः रावणः तं शान्तिप्रस्तावनं तिरस्कृत्य हनुमन्तं मारयितुं प्रयत्नं कृतवान्, तदा कुपितः मारुतिः हनुमन्तः सम्पूर्णलङ्कानगरीम् अग्निना ज्वालयितवान्।
अत्र सर्वं वृत्तान्तं श्रीरामचन्द्रम् उक्तवान्। श्रीरामचन्द्रः सुग्रीवस्य सैन्यः इत्युक्ते वानराः, सुग्रीवस्य सैन्यस्य साहाय्येन समुद्रस्य उपरि सेतुनिर्माणं कृत्वा लङ्कानगरीं प्राप्तवान्। तत्र भीकरयुद्धे रावणं, कुम्भकर्णं, मेघनादम् इत्यादि अनेकानां राक्षसानां हन्तवान् श्रीरामः। पश्चात् विभीषणस्य पट्टाभिषेकम् अभवत्। तत्पश्चात् सर्वे अयोध्यानगरीं प्रति गतवन्तः। कालान्तरे नीतिं पालयितुं श्रीरामचन्द्रः सीतादेवी काननं प्रति प्रेषितवान्। तत्र लवकुशयोः जननम् अभवत्। तत्पश्चात् श्रीरामचन्द्रस्य अश्वमेधयज्ञम् अभवत्। तन्मूलके रामसीतयोः मिलनम् अभवत्। अन्ते सीतादेव्यां भूमिं प्रवेशम् अपि च श्रीरामचन्द्रस्य वैकुण्ठप्रस्थानम् इति रामायणम्। रामायणे भ्रातृप्रेमः, रामनामशक्तिः, हनुमद्भक्तिः, सीतायाः पातिव्रत्यं, रामचन्द्रस्य औदार्यम् अपि च अनेकाः सद्गुणाः इति अनेकाः सद्गुणाः निरूपिताः। अस्माकं दैनन्दिनजीवने यदि एतान् सद्विचारान् यथाशक्यम् उपयुज्य अस्माकं जीवनस्य सार्थकं प्रापयामः इति मम प्रार्थना। अन्ते श्रीरामचन्द्रः सर्वेभ्यः आयुरारोग्यम्, ऐश्वर्यं, श्रियं, बलं च सर्वम् अनुग्रहयन्तु इति प्रार्थयित्वा विरमामि। अति उत्तमम्, अत्युत्तमम्, उत्तमम् उत्तमम्, सम्यक् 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 अस्ति। महोदय, एकः प्रश्नः अस्ति। रामायणं सीतायाः चरितम् इति उक्तवान्। तत् विषये किञ्चित् अहम् एवं वदितुम् इच्छामि। रामायणं रामस्य आयनं वा सीतायाः कथा वा, तस्य एतत् काव्ये यत् सद्विचाराः सन्ति तान् वयं सर्वे द्रष्टनीयं, पश्यनीयं, दृश्यनीयम् इति मम विचारः। सीताकथा इत्यपि वदितुं शक्नुवन्ति, परन्तु यत् सद्विचाराः अत्र निरूपिताः तान् अस्माकं जीवने उपयोगनीयम्। इम्प्लिमेण्ट् इट् इन् अवर् लैफ्। मम विचारः। अहं न जानामि सीताकथा वा इति, परन्तु अत्र अनेकाः सद्विचाराः अस्ति एवम् एतद् अहं जानामि। धन्यवादः।